अथ श्रीमूकपञ्चसती स्तुतिशतकं श्लोकास् 16 to 20। तन्वानं निजकेलिसौधसरणिं नैसर्गिकीणां गिरां केदारं कविमल्लसूक्तिलहरी सस्यश्रियां शाश्वतम्। अम्हो वञ्चनचुञ्चुकिञ्चन भजे काञ्चीपुरीमण्डनं पर्यायच्छविपाकशासनमणेः पौष्पेशवं पौरुषम्। आलोके मुखपङ्कजे च दधति सौधाकरीं चातुरीं चूडालङ्क्रियमाणपङ्कजवनी वैरागमप्रक्रिया। मुग्धस्मेरमुखी मनस्तनतटी मूर्च्छालमध्याञ्चिता काञ्चीसीमनिकामिनी विजयते काचिज्जगन्मोहिनी। यस्मिन्नम्ब भवत्कटाक्षरजनी मन्देऽपि मन्दस्मित ज्योत्स्ना संस्नपिता भवत्यभिमुखी तं प्रत्यहो देहिनम्। द्रक्ष्यामाक्षिकमाधुरीमदभरव्रीडाकरी वैखरी कामाक्षि स्वयमातनोत्यभिसृतिं वामे क्षणेव क्षणम्। कालिन्दीजलकान्तयस्मितरुचि स्वर्वाहिनी पाथसी प्रौढध्वान्तरुचस्फुटाधरमहो लौहित्यसन्ध्योदये। माणिक्योपलकुण्डलांशुशिखिनी व्यामिश्रधूमश्रियः कल्याणैकभुवः कटाक्षसुषमाः कामाक्षि राजन्ति ते। कलकलरणत्काञ्ची काञ्ची विभूषणमालिका कचभरलसच्चन्द्रा चन्द्रावतंससधर्मिणी। कविकुलगिरश्रावं श्रावं मिलत्पुलकाङ्कुरा विरचितशिरः कम्पा कम्पातटे परिशोभते।